ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांग परशुमृगवरां भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ श्रीपुष्पदन्तकृतः शिवमहिम्नः स्तोत्रः। पुष्पदन्त उवाच। ते परम विदुषो जगत्सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे पर्वाचीने पतति न मनः कस्य न वचः। मधुक्षीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वा कपिसुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथन पुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत् जगदुदय रक्षा प्रलयकृत्। त्रयी वस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरद रमणीयां रमणी प्रियन्तुं व्याक्रोशिं विदधतैहैके जडधियः। किमीहः किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वा यन्वसरदुष्टो हतधियः। कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगताम्। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं
भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवन जनने कः परिकरो यतो मन्दास्त्वां पत्यमरवर संशिरति मे त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्या ऋजुकुटिलनाना पथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव मोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तं तामृद्धिं दधति तु भवद्भूप्रणीतां नहि स्वात्मा रामं वृषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् ब्रूते सकलमपरस्त्वं ध्रुवमिति परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव सुवन् जिहरेऽपि त्वां न खलु ननु धृष्टा मुखरता त्वात्मानं यत्ना यद्युपरि विरिञ्चिर्हरिरधः परिच्छेतुं याता वनिलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा वरगुरुगृहभ्यां गिरिशयत् स्वयं तस्थेताभ्यां त्वयि किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहु नभृतरणकण्डूपरवशा शिरः पद्मश्रेणी रचित चरणाम्भो रुहबले स्थिरायास्त्वद्भक्ते त्रिपुरहर विस्फुर्जितमिदम् अमुष्य त्वत्सेवा समधिगत सारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्य पाताले व्यलसचलिताङ्गुष्ठ शिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचेतो मुह्यति खलः यदङ्घ्रि सूत्राम्नो वरद परमोच्चैरपि सतिम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् परिवसितरी त्वच्चरणयो न तस्याप्युन्नत्यै भवति शिरसस्त्वयनवतिः अकाण्ड ब्रह्माण्ड क्षयचकित देवा सुरकृपा विधेयस्यासीद्यस्त्रिनयन विषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न
श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्ग व्यसनिनः असिद्धार्था नैव क्वचिदपि सदेव सुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा स पश्यन्नीशत्वामितरसुर साधारणमभूत् स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुजपरिघरुग्ण ग्रहगणम् मुहुर्द्योर्दोऽस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्षायै त्वं नटसि धनुवामैव विभूता वियद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराङ्ग्यः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोन्नेयं घृतमहिम दिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयो यदेको नेतस्मिन् निजमुदहरे नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलजोगे क्रतुमताम् क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वं सम्प्रेक्ष्य क्रतुषु फलदानं प्रतिभुवं श्रुतौ श्रद्धां बद्धा दृढपरिकरः कर्मसु जनः क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम् ऋषीणामार्त्वेज्यं शरणदसदस्याः सुरगणा क्रतुभ्रेशस्त्वत्तः क्रतुफलविधान व्यसनिनः ध्रुवं कर्तुं श्रद्धा विधुरमभिचारा यहि मखाः सतां वर्त्म त्यक्त्वा श्रुतिसमधिगम्यं सह भुवम् घृणामप्युन्मूल्य स्वजनविषयस्नेहगुणिताम् द्विजः कृन्तं पादे पितरमपराद्धं त्वयि विभो मनुष्यत्वं सद्यस्त्रिदश परिणामेन विजहौ प्रजानाथं नाथ
प्रसभमभितं स्वं दुहितरम् गतं रोहिद्भूतं रिरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्रा कृतममुं प्रदन्तं तेद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसा धृतधनुषमहनाय कृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहात् घटनात् अवैति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा स्मरहरपिशाचा सहचरा चिताभस्मालेपः स्रगपिण्डिकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैव मखिलं तथापि स्मत्रीणां वरद परमं मङ्गलमसि मनः प्रत्यग्चित्ते सविधमविधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः यदालोक्याह्लादं हृद इव निमज्य मृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतिगिरं न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि रयितिस्रो वृत्तिस्त्रिभुवनमथोत्रि नपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिभिरवरुन्धान मणुभिः समस्तं व्यस्तं त्व शरणदगृणात्यो मिति पदम् भव शर्वो रुद्रः पशुपतिरथोग्रः स च महान् तथा भीमेशान द्वितीयदभिधानास्तकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियवरदवेष्ठाय च नमः नमः क्षोदिष्ठाय स्मरहरमहेष्ठाय च नमः नमो वरसिष्ठाय त्रिनयनयविष्ठाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः रजसे विश्वोत्पत्तौ भवाय नमो नमः जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः
प्रबलतमसे तत्संहारे हराय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमो लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरद चरणयोस्ते वाक्यपुष्पोपहारम् वपुः प्रादुर्भावाद्नुतमितदं जन्मनि पुरारे न क्वापि क्षणमपि भवन्तं प्रणतवान् न मन्मुक्तः सम्प्रत्यः मलनुरग्रे व्यनति मा नीति सक्षन्तव्यं तदिदमपराधद्वयमपि असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहर्हरनवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापराः स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नः स्तव पाठस्य कलां नार्हन्ति षोडशीम् कुसुमदशन नाम सर्वगन्धर्वराजः शशिधरमौलैर्देवदेवस्य दासः स खलु निजमहिम्नो भक्त एवास्य रोषात् स्तवनमिदमकार्षीत् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तं प्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण
कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इति गन्धर्वराजपुष्पदन्तकृतं शिवमहिम्नः स्तोत्रं शिवार्पणमस्तु।